ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य सप्तदशः पाठः। सप्तदशः अकारान्तः पुल्लिङ्गः, सप्तदश शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः प्रथमा विभक्तिः एकवचनं। सप्तदशः विशेषणं, पाठः विशेष्यः। सप्त च दश च सप्तदश, सप्तदशानां पूरणः सप्तदशः, 17वां पाठ। आज्यानुवर्ती हीरकः, आज्यानुवर्ती नकारान्तः पुल्लिङ्गः, आज्यानुवर्तिन् शब्दः प्रथमा विभक्तिः एकवचनं। हीरकः अकारान्तः पुल्लिङ्गः, हीरकशब्दः प्रथमा विभक्तिः एकवचनं। आज्याम् अनुवर्तितुं शीलं यस्य सः आज्यानुवर्ती, आज्ञा का पालन करने वाला हीरक। अनुशिष्टो गजो भवति सौम्यश्चतुरश्च, अनुशिष्टः अकारान्तः पुल्लिङ्गः, अनुशिष्टशब्दः प्रथमा विभक्तिः एकवचनं। गजः अकारान्तः पुल्लिङ्गः, गजशब्दः प्रथमा विभक्तिः एकवचनं। भवति भूसत्तायां धातुः, लट्लकार प्रथमपुरुषः एकवचनं। सौम्यः अकारान्तः पुल्लिङ्गः, सौम्यशब्दः प्रथमा विभक्तिः एकवचनं। चतुरः अकारान्तः पुल्लिङ्गः, चतुरशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः। अनुशिष्टः विशेषणं, गजः विशेष्यः। अनुशासित हाथी सौम्य और चतुर होता है। राजगृहस्य भूषणं विभवस्य लक्षणम् अधिकारस्य च मूर्तिरेव स प्रतिभाति। राजगृहस्य अकारान्तः पुल्लिङ्गः, राजगृहशब्दः षष्ठी विभक्तिः एकवचनं। भूषणम् अकारान्तः नपुंसकलिङ्गः, भूषणशब्दः प्रथमा विभक्तिः एकवचनं। विभवस्य अकारान्तः पुल्लिङ्गः, विभवशब्दः षष्ठी विभक्तिः एकवचनं। लक्षणम् अकारान्तः नपुंसकलिङ्गः, लक्षणशब्दः प्रथमा विभक्तिः एकवचनं। अधिकारस्य अकारान्तः पुल्लिङ्गः, अधिकारशब्दः षष्ठी विभक्तिः एकवचनं। च अव्ययः। मूर्तिः इकारान्तः स्त्रीलिङ्गः, मूर्तिशब्दः प्रथमा विभक्तिः एकवचनं। एव अव्ययः। सः सर्वनामपुल्लिङ्गः, तत्शब्दः प्रथमा विभक्तिः एकवचनं। प्रतिभाति प्रतिपूर्वक भादीप्तौ धातुः, लट्लकार प्रथमपुरुषः एकवचनं। राज्यां गृहं राजगृहं तस्य राजगृहस्य, वह राजगृह का आभूषण संपत्ति का चिन्ह और अधिकार की मूर्ति ही लगता है। उत्सवे संग्रामे च धीरं चलत्यसौ सदैव अग्रभागे। उत्सवे अकारान्तः पुल्लिङ्गः, उत्सवशब्दः सप्तमी विभक्तिः एकवचनं। संग्रामे अकारान्तः पुल्लिङ्गः, संग्रामशब्दः सप्तमी विभक्तिः एकवचनं। च अव्ययः। धीरम् अकारान्तः नपुंसकलिङ्गः, धीरशब्दः प्रथमा विभक्तिः एकवचनं। चलति चलगतौ धातुः, लट्लकार प्रथमपुरुषः एकवचनं। असौ सर्वनामपुल्लिङ्गः, अदस् शब्दः प्रथमा विभक्तिः एकवचनं। सदा अव्ययः। एव अव्ययः। अग्रभागे अकारान्तः पुल्लिङ्गः, अग्रभागशब्दः सप्तमी विभक्तिः एकवचनं। वह उत्सव और युद्ध में सदैव आगे धैर्यपूर्वक चलता है। बह्व्यः कथाः श्रूयन्ते गजस्य चातुर्यस्य धैर्यस्य च। बह्व्यः ईकारान्तः स्त्रीलिङ्गः, बह्वी शब्दः प्रथमा विभक्तिः बहुवचनं। कथाः आकारान्तः स्त्रीलिङ्गः, कथाशब्दः प्रथमा विभक्तिः बहुवचनं। श्रूयन्ते श्रुश्रवणे धातुः, लट्लकार प्रथमपुरुषः बहुवचनं। गजस्य अकारान्तः पुल्लिङ्गः, गजशब्दः षष्ठी विभक्तिः एकवचनं। चातुर्यस्य अकारान्तः नपुंसकलिङ्गः, चातुर्यशब्दः षष्ठी विभक्तिः एकवचनं। धैर्यस्य अकारान्तः नपुंसकलिङ्गः, धैर्यशब्दः षष्ठी विभक्तिः एकवचनं। च अव्ययः। बह्व्यः विशेषणं, कथाः विशेष्यः। हाथी की चतुरता के और धैर्य के बहुत सारी कथाएं सुनी जाती हैं। पुरा किल कस्यापि नृपतेरासीत् हीरको नाम गजः। पुरा अव्ययः, किल अव्ययः, कस्य सर्वनामपुल्लिङ्गः, किं शब्दः षष्ठी विभक्तिः एकवचनम्। अपि अव्ययः। नृपतेः इकारान्तः पुल्लिङ्गः, नृपतिशब्दः षष्ठी विभक्तिः एकवचनम्। आसीत् असभुवि धातुः, लङ्लकार प्रथमपुरुषः एकवचनं। हीरकः अकारान्तः पुल्लिङ्गः, हीरकशब्दः प्रथमा विभक्तिः एकवचनं। नाम अव्ययः। गजः अकारान्तः पुल्लिङ्गः, गजशब्दः प्रथमा विभक्तिः एकवचनं। कस्य विशेषणं, नृपतेः विशेष्यः। हीरकः विशेषणं, गजः विशेष्यः। प्राचीन काल में किसी राजा के पास
हीरक नाम का हाथी था। अनुशासनेन सोऽभवत् अतीव सुशीलः आज्ञाधीनश्च। अनुशासनेन अकारान्तः नपुंसकलिंग अनुशासन शब्दः तृतीया विभक्तिः एकवचनं, सः सर्वनामपुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनम्, अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनम्, अतीव अव्ययः सुशीलः अकारान्तः पुल्लिङ्गः सुशीलशब्दः प्रथमा विभक्तिः एकवचनम्, आज्ञाधीनः अकारान्तः पुल्लिङ्गः आज्ञाधीनशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। वह अनुशासन के द्वारा बहुत ही सुशील और आज्ञाधीन हुआ। यद्यदाज्ञापयत् तस्य पालकः तत्तत् शीघ्रमन्वतिष्ठत् सः। यत् सर्वनाम नपुंसकलिंग यत् शब्दः द्वितीया विभक्तिः एकवचनं, यत् आज्ञापयत् आङ्पूर्वक ज्ञापि धातुः लङ्लकार प्रथमपुरुषः एकवचनं, तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं, पालकः अकारान्तः पुल्लिंगः पालकशब्दः प्रथमा विभक्तिः एकवचनं, तत् सर्वनाम नपुंसकलिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं, शीघ्रम् अकारान्तः नपुंसकलिंग शीघ्रशब्दः प्रथमा विभक्तिः एकवचनम्, अन्वतिष्ठत् अनुपूर्वक स्थागति निवृत्तौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं, सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनम्। उसका स्वामी जिस जिसको आज्ञा दिया उसको वह शीघ्र ही किया। पालकस्य भार्या कुमारश्च तस्य सविशेषं परिचितौ स्नेहेन तमपोषयताम्। पालकस्य अकारान्तः पुल्लिङ्गः पालकशब्दः षष्ठी विभक्तिः एकवचनं, भार्या आकारान्तः स्त्रीलिङ्गः भार्या शब्दः प्रथमा विभक्तिः एकवचनं, कुमारः अकारान्तः पुल्लिङ्गः कुमारशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः, तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं, सविशेषम् अव्ययः परिचितौ अकारान्तः पुल्लिङ्गः परिचितशब्दः प्रथमा विभक्तिः द्विवचनं, स्नेहेन अकारान्तः पुल्लिङ्गः स्नेहशब्दः तृतीया विभक्तिः एकवचनं, तं सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनम्, अपोषयतां पुषपुष्टौ धातुः निजन्त लङ्लकार प्रथमपुरुषः द्विवचनम्। उसके विशेष रूप से परिचित पालक की भार्या और कुमार स्नेह से उसका पालन किया। अथैकदा कोऽपि शत्रुरभ्यद्रवत् तं नृपतिम्। अथ अव्ययः एकदा अव्ययः कः सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनम्, अपि अव्ययः शत्रुः उकारान्तः पुल्लिंगः शत्रुशब्दः प्रथमा विभक्तिः एकवचनम्, अभ्यद्रवत् अभिपूर्वक द्रुगतिस्थर्ययोः धातुः लङ्लकार प्रथमपुरुषः एकवचनं, तं सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं, नृपतिम् इकारान्तः पुल्लिंगः नृपतिशब्दः द्वितीया विभक्तिः एकवचनम्। कः विशेषणं शत्रुः विशेष्यः, तं विशेषणं नृपतिं विशेष्यः। एक बार कोई शत्रु उस राजा पर आक्रमण किया। तेन सह योद्धुं नगरात् बहिरनयत् स राजा चतुरंगयुतां स्वसेनां। तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं, सह अव्ययः योद्धुम् अव्ययः, नगरात् अकारान्तः नपुंसकलिंग नगरशब्दः पंचमी विभक्तिः एकवचनं, बहिः अव्ययः अनयत् णीय प्रापणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं, सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं, राजा नकारान्तः पुल्लिंगः राजन् शब्दः प्रथमा विभक्तिः एकवचनं, चतुरंगयुताम् आकारान्तः स्त्रीलिंगः चतुरंगयुता शब्दः द्वितीया विभक्तिः एकवचनं, स्वसेनाम् आकारान्तः स्त्रीलिंगः स्वसेना शब्दः द्वितीया विभक्तिः एकवचनं। सः विशेषणं राजा विशेष्यः, चतुरंगयुतां विशेषणं स्वसेनां विशेष्यः। चत्वारि अंगानि यस्य तत् चतुरंगं, चतुरंगेन युता चतुरंगयुता तां चतुरंगयुतां, स्वस्य सेना स्वसेना तां स्वसेनां। वह राजा उसके साथ युद्ध करने के लिए 4 अंगों से युक्त अपनी सेना को नगर से बाहर ले गया। स्थाने स्थाने च स्थापितवान् विक्रांतान् योधान्। स्थाने अकारान्तः नपुंसकलिंग स्थान शब्दः सप्तमी विभक्तिः एकवचनं, च अव्ययः स्थापितवान् तकारान्तः पुल्लिंगः स्थापितवत् शब्दः प्रथमा विभक्तिः एकवचनं, विक्रांतान्
आकारान्तः पुल्लिङ्गः विक्रान्तशब्दः द्वितीया विभक्तिः बहुवचनं योधान् आकारान्तः पुल्लिङ्गः योधशब्दः द्वितीया विभक्तिः बहुवचनं विक्रान्तान् विशेषणं योधान् विशेष्यः स्थान स्थान पर वीर योद्धाओं को रखा समरभूमेरुन्नते मध्यभागे स्थापितो हीरकः समरभूमेः इकारान्तः स्त्रीलिङ्गः समरभूमिशब्दः षष्ठी विभक्तिः एकवचनम् उन्नते अकारान्तः पुल्लिङ्गः उन्नतशब्दः सप्तमी विभक्तिः एकवचनं मध्यभागे अकारान्तः पुल्लिङ्गः मध्यभागशब्दः सप्तमी विभक्तिः एकवचनं स्थापितः अकारान्तः पुल्लिङ्गः स्थापितशब्दः प्रथमा विभक्तिः एकवचनं हीरकः अकारान्तः पुल्लिङ्गः हीरकशब्दः प्रथमा विभक्तिः एकवचनम् उन्नते विशेषणं मध्यभागे विशेष्यः स्थापितः विशेषणं हीरकः विशेष्यः समरस्य भूमिः समरभूमिः तस्य समरभूमेः युद्ध भूमि के उन्नत मध्य भाग में हीरक रखा गया तस्य पृष्ठे व्यराजत रौप्यमयम् आसनं राजचिह्नाङ्किता च पताका तस्य सर्वनामपुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं पृष्ठे अकारान्तः नपुंसकलिङ्ग पृष्ठशब्दः सप्तमी विभक्तिः एकवचनं व्यराजत विपूर्वक राजरी दीप्तौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं रौप्यमयम् अकारान्तः नपुंसकलिङ्ग रौप्यमय शब्दः प्रथमा विभक्तिः एकवचनम् आसनम् अकारान्तः नपुंसकलिङ्ग आसनशब्दः प्रथमा विभक्तिः एकवचनं राजचिह्नाङ्किता आकारान्तः स्त्रीलिङ्गः राजचिह्नाङ्किता शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः पताका आकारान्तः स्त्रीलिङ्गः पताका शब्दः प्रथमा विभक्तिः एकवचनं रौप्यमयं विशेषणम् आसनं विशेष्यः राजचिह्नाङ्किता विशेषणं पताका विशेष्यः राज्यः चिह्नः राजचिह्नः राजचिह्नेन अंकिता राजचिह्नाङ्किता उसके पीठ पर चांदी से युक्त आसन और राजचिह्न से अंकित पताका था हस्तिपको हीरकस्य मस्तके अंकुशं गृहीत्वा उपाविशत् हस्तिपकः अकारान्तः पुल्लिङ्गः हस्तिपकशब्दः प्रथमा विभक्तिः एकवचनं हीरकस्य अकारान्तः पुल्लिङ्गः हीरकशब्दः षष्ठी विभक्तिः एकवचनं मस्तके अकारान्तः नपुंसकलिङ्गः मस्तकशब्दः सप्तमी विभक्तिः एकवचनम् अंकुशम् अकारान्तः पुल्लिङ्गः अंकुशशब्दः द्वितीया विभक्तिः एकवचनं गृहीत्वा अव्ययः उपाविशत् उपपूर्वक विषप्रवेशने धातुः लङ्लकार प्रथमपुरुषः एकवचनम् हाथी को चलाने वाला हीरक के मस्तक पर अंकुश को लेकर बैठा अचिरादेव युद्धम आरब्धम अचिरात अव्ययः आरब्धम अकारान्तः नपुंसकलिङ्ग आरब्ध शब्दः प्रथमा विभक्तिः एकवचनं युद्धम अकारान्तः नपुंसकलिङ्ग युद्ध शब्दः प्रथमा विभक्तिः एकवचनम् आरब्धम विशेषणं युद्धम विशेष्यः शीघ्र ही युद्ध आरंभ हुआ अत्रान्तरे हीरकस्य चालकः निशितेन बाणेन उरसि विद्धः सन् तस्मिन्नेव क्षणे मृतः अत्रान्तरे अत्र अव्ययः अन्तरे अव्ययः हीरकस्य अकारान्तः पुल्लिङ्गः हीरकशब्दः षष्ठी विभक्तिः एकवचनं चालकः अकारान्तः पुल्लिङ्गः चालकशब्दः प्रथमा विभक्तिः एकवचनं निश्चितेन अकारान्तः पुल्लिङ्गः निश्चितशब्दः तृतीया विभक्तिः एकवचनं बाणेन अकारान्तः पुल्लिङ्गः बाणशब्दः तृतीया विभक्तिः एकवचनं उरसि सकारान्तः नपुंसकलिङ्ग उरस् शब्दः सप्तमी विभक्तिः एकवचनं विद्धः अकारान्तः पुल्लिङ्गः विद्धशब्दः प्रथमा विभक्तिः एकवचनं सन् तकारान्तः पुल्लिङ्गः सत् शब्दः प्रथमा विभक्तिः एकवचनं तस्मिन् सर्वनामपुल्लिङ्ग तत् शब्दः सप्तमी विभक्तिः एकवचनम् एव अव्ययः क्षणे अकारान्तः पुल्लिङ्गः क्षणशब्दः सप्तमी विभक्तिः एकवचनं मृतः अकारान्तः पुल्लिङ्गः मृतशब्दः प्रथमा विभक्तिः एकवचनं निशितेन विशेषणं बाणेन विशेष्यः तस्मिन् विशेषणं क्षणे विशेष्यः इसी बीच हीरक का चालक नुकीले बाण के द्वारा बींधा हुआ
उसी क्षण मर गया। किंचित परांगमुखी भूतम च नृपस्य सैन्यम। किंचित अव्ययः परांगमुखी भूतम अकारान्तः नपुंसकलिंग परांगमुखी भूत शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः नृपस्य अकारान्तः पुल्लिंगः नृपशब्दः षष्ठी विभक्तिः एकवचनं सैन्यम अकारान्तः नपुंसकलिंग सैन्यशब्दः प्रथमा विभक्तिः एकवचनं। सेना थोड़ी उदास हुई। राजा की सेना थोड़ी उदास हुई। अरिभिर्वेष्टितो अभवत् हीरकः। अरिभिः इकारान्तः पुल्लिंगः अरिशब्दः तृतीया विभक्तिः बहुवचनं वेष्टितः अकारान्तः पुल्लिंगः वेष्टितशब्दः प्रथमा विभक्तिः एकवचनम् अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं हीरकः अकारान्तः पुल्लिंगः हीरकशब्दः प्रथमा विभक्तिः एकवचनं। हीरक शत्रुओं से घिर गया। परम स्वस्थानान् नैकमपि पदम् अचलत्। परम अव्ययः स्वस्थानात् अकारान्तः नपुंसकलिंग स्वस्थानशब्दः पंचमी विभक्तिः एकवचनं न अव्ययः एकं सर्वनाम नपुंसकलिंग एकशब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः पदम् अकारान्तः नपुंसकलिंग पदशब्दः द्वितीया विभक्तिः एकवचनम् अचलत् चलगतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। पर अपने स्थान से एक पग भी नहीं हिला। चालकस्य न कापि आज्ञा तेन श्रुता तस्मात् तत्रैव स्थातव्यमिति तस्य निश्चयः। चालकस्य अकारान्तः पुल्लिंगः चालकशब्दः षष्ठी विभक्तिः एकवचनं न अव्ययः का सर्वनाम स्त्रीलिंग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः आज्ञा आकारान्तः स्त्रीलिंगः आज्ञा शब्दः प्रथमा विभक्तिः एकवचनं तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं श्रुता आकारान्तः स्त्रीलिंगः श्रुता शब्दः प्रथमा विभक्तिः एकवचनं तस्मात् सर्वनाम नपुंसकलिंग तत् शब्दः पंचमी विभक्तिः एकवचनं तत्र अव्ययः एव अव्ययः स्थातव्यम् अकारान्तः नपुंसकलिंग स्थातव्य शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं निश्चयः अकारान्तः पुल्लिंगः निश्चय शब्दः प्रथमा विभक्तिः एकवचनं। का विशेषणम् आज्ञा विशेष्यः श्रुता विशेषणम्। उसके द्वारा चालक की कोई भी आज्ञा नहीं सुनी गई, उसीलिए वहीं ठहरना चाहिए, ऐसा उसका निश्चय है। ततस्तेन नृपतिना दूरात् स हीरको दृष्टः। ततः अव्ययः तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं नृपतिना इकारान्तः पुल्लिंगः नृपतिशब्दः तृतीया विभक्तिः एकवचनं दूरात् अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं हीरकः अकारान्तः पुल्लिंगः हीरकशब्दः प्रथमा विभक्तिः एकवचनं दृष्टः अकारान्तः पुल्लिंगः दृष्टशब्दः प्रथमा विभक्तिः एकवचनं। तेन विशेषणं नृपतिना विशेष्यः सः विशेषणं हीरकः विशेष्यः दृष्टः विशेषणम्। उसके बाद उस राजा के द्वारा दूर से वह हीरक देखा गया। तदा स्वसैनिकान् उद्दिश्य सोऽवदत्। तदा अव्ययः स्वसैनिकान् अकारान्तः पुल्लिंगः स्वसैनिकशब्दः द्वितीया विभक्तिः बहुवचनम् उद्दिश्य अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनम् अवदत्। वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। स्वस्य सैनिकः स्वसैनिकः तान् स्वसैनिकान्। तब अपने सैनिकों को उद्देशित करके वह बोला। धिक् युष्मान् रे भीरवः। धिक् अव्ययः युष्मान् सर्वनाम युष्मत् शब्दः द्वितीया विभक्तिः बहुवचनं रे अव्ययः भीरवः उकारान्तः पुल्लिंगः भीरुशब्दः संबोधन प्रथमा विभक्तिः बहुवचनं। हे कायरों तुम्हें धिक्कार है। पश्यत पशुरपि स हीरकः स्वस्थानान् न चलति। पश्यत दृशिर प्रेक्षणे धातुः लोट लकार मध्यम पुरुषः एक बहुवचनं पशुः उकारान्तः पुल्लिंगः पशुशब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं हीरकः अकारान्तः पुल्लिंगः हीरकशब्दः प्रथमा विभक्तिः एकवचनं स्वस्थानात्
अकारान्तः नपुंसकलिङ्गस्वस्थानशब्दः पंचमे विभक्तिः एकवचनं न अव्ययः चलति चलगतौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। देखो वह हीरक पशु भी अपने स्थान से नहीं हिल रहा है। कथम तर्हि पताकां त्यक्त्वा समरान् निवृत्ता यूयं। कथम अव्ययः तर्हि अव्ययः पताकाम्। आकारान्तः स्त्रीलिङ्गः पताका शब्दः द्वितीया विभक्तिः एकवचनं त्यक्त्वा अव्ययः समरात्। अकारान्तः पुल्लिङ्गः समरशब्दः पंचमे विभक्तिः एकवचनं निवृत्ताः। अकारान्तः पुल्लिङ्गः निवृत्तशब्दः प्रथमा विभक्तिः बहुवचनं यूयम्। सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः बहुवचनं। तो कैसे तुम लोग पताका को छोड़कर युद्ध से लौट आए। गच्छत पुनरेकदा रिपुसंहारं कृत्वा हीरकं पताकां च आनयत। गच्छत गमलरिगतौ धातुः लोट् लकार मध्यमपुरुषः बहुवचनं पुनः अव्ययः एकदा अव्ययः रिपुसंहारम्। अकारान्तः पुल्लिङ्गः रिपुसंहारशब्दः द्वितीया विभक्तिः एकवचनं कृत्वा अव्ययः हीरकम्। अकारान्तः पुल्लिङ्गः हीरकशब्दः द्वितीया विभक्तिः एकवचनं पताकाम्। आकारान्तः स्त्रीलिङ्गः पताका शब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः आनयत। णीय प्रापणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। फिर से एक बार जाओ और शत्रु का संहार करके हीरक और पताका को लाओ। इत्येतं रिपवचनं श्रुत्वा रिपुसैन्ये स्वपताकां च दृष्ट्वा सोत्साहं सरभसं च शत्रुं प्रत्यभ्यद्रवन्स्ते सैनिकाः। इति अव्ययः एतत्। सर्वनाम नपुंसकलिङ्ग एतत् शब्दः द्वितीया विभक्तिः एकवचनं नृपवचनम्। अकारान्तः नपुंसकलिङ्ग नृपवचनशब्दः द्वितीया विभक्तिः एकवचनं श्रुत्वा अव्ययः रिपुसैन्ये। अकारान्तः नपुंसकलिङ्ग रिपुसैन्य शब्दः सप्तमी विभक्तिः एकवचनं स्वपताकाम्। आकारान्तः स्त्रीलिङ्गः स्वपताका शब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः दृष्ट्वा अव्ययः सोत्साहम् अव्ययः सरभसम् अव्ययः च अव्ययः शत्रुम्। उकारान्तः पुल्लिङ्गः शत्रुशब्दः द्वितीया विभक्तिः एकवचनं प्रत्यभ्यद्रवन्। प्रति अभिपूर्वक द्रुगतिस्थैर्ययोः धातुः लङ्लकार प्रथमपुरुषः बहुवचनं ते। सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं सैनिकाः। अकारान्तः पुल्लिङ्गः सैनिकशब्दः प्रथमा विभक्तिः बहुवचनम्। एतद् विशेषणं नृपवचनं विशेष्यः। ते विशेषणं सैनिकाः विशेष्यः। नृपस्य वचनं नृपवचनं तत् नृपवचनम्। रिपोः सैन्यं रिपुसैन्यं तस्मिन् रिपुसैन्ये स्वस्य पताका स्वपताका तां स्वपताकाम्। उत्साहेन सह सोत्साहं रभसेन सह सरभसम्। इस नृपवचन को सुनकर शत्रु की सेना में अपनी पताका को देखकर वे सैनिक उत्साह के साथ प्रचंड के साथ शत्रु पर आक्रमण किए। अनपेक्षितेन तेनापातेन उत्सादितं तत् शत्रु सैन्यम्। अनपेक्षितेन अकारान्तः पुल्लिङ्गः अनपेक्षित शब्दः तृतीया विभक्तिः एकवचनं तेन। सर्वनाम पुल्लिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं आपातेन। अकारान्तः पुल्लिङ्गः आपात शब्दः तृतीया विभक्तिः एकवचनं उत्सादितम्। अकारान्तः नपुंसकलिङ्ग उत्सादित शब्दः प्रथमा विभक्तिः एकवचनं तत्। सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं शत्रुसैन्यम्। अकारान्तः नपुंसकलिङ्ग शत्रुसैन्य शब्दः प्रथमा विभक्तिः एकवचनम्। अनपेक्षित उस आक्रमण से वह शत्रु की सेना हार गई। पुनश्च स्वजनैर्वेष्टितो अभवत् स हीरकः। पुनः अव्ययः च अव्ययः स्वजनैः। अकारान्तः पुल्लिङ्गः स्वजनशब्दः तृतीया विभक्तिः बहुवचनं वेष्टितः। अकारान्तः पुल्लिङ्गः वेष्टितशब्दः प्रथमा विभक्तिः एकवचनम् अभवत्। भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः
सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं हीरकः अकारान्तः पुल्लिङ्गः हीरकशब्दः प्रथमा विभक्तिः एकवचनं सः विशेषणं हीरकः विशेष्यः। वह हीरक फिर अपने लोगों से घिर गया। धन्योऽसौ धीरः पशुः येन एवं निर्जितः शत्रुः। धन्यः अकारान्तः पुल्लिङ्गः धन्यशब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं धीरः अकारान्तः पुल्लिङ्गः धीरशब्दः प्रथमा विभक्तिः एकवचनं पशुः उकारान्तः पुल्लिङ्गः पशुशब्दः प्रथमा विभक्तिः एकवचनं येन सर्वनाम नपुंसकलिङ्ग सर्वनाम पुल्लिङ्ग यत् शब्दः तृतीया विभक्तिः एकवचनम् एवम् अव्ययः निर्जितः अकारान्तः पुल्लिङ्गः निर्जितशब्दः प्रथमा विभक्तिः एकवचनं शत्रुः उकारान्तः पुल्लिङ्गः शत्रुशब्दः प्रथमा विभक्तिः एकवचनं। धन्यः असौ धीरः विशेषणानि पशुः विशेष्यः। वह धीर पशु धन्य है जिसके द्वारा शत्रु पूर्ण रूप से जीत लिया गया। इति सप्तदशः पाठः।